सकम शतावरुणस्यास्तम्भनं असीवरुणस्यास्तम्भसर्जनमिति स्कम्भासर्जनम् असि उन्मुक्त इत्युतो मुक्तः वरुणस्यापाशः अग्नेः आतिथ्यम् असि विष्णवे त्वा सोमस्य आतिथ्यम् असि विष्णवे त्वा अतिथेः आतिथ्यम् असि विष्णवे त्वा अग्नये त्वा रायस्पोषदामन्न इति रायस्पोष दावन्ने विष्णवे त्वा सेनाय त्वा सोमभृत इति सोम भृते विष्णवे त्वा या ते धामानि हविषा यजन्तीता ते विश्वा परिभोरिति परिभूः अस्तु यज्ञम् गयस्फान इति गयास्फानः प्रतरण इति प्रातरणः सुवीर इति सुवीरः अवीरहेत्यवीराः प्रेति चरा सोमा दुर्यान् अदित्याः सदः असि अदित्य सदः येति सीता वरुणः असि धृतव्रत इति धृता व्रतः वारुणम् असि संयोरिति संयोः देवानां सख्यात् मा देवानां तपसः चेत्स्महे आपतय इत्यापतेः त्वा गृह्णामि परिपतय इति परिपतेः त्वा गृह्णामि तनोनप्रगिति तनोनप्रे त्वा गृह्णामि साक्वराय त्वाहा गृह्णामि सक्मन्ने प्रोजिष्ठाय त्वाहा गृह्णामि अनाधृष्टमित्यनाधृष्टम् असि अनाधृष्यमित्यनाधृष्यम् देवानाम् ओजः अभिषस्तिपा इत्यभिषस्तिपाः अनभिषस्तेऽन्यमित्यनभिषस्तेऽन्यम् अन्विति मे दीक्षा दीक्षापतिरिति दीक्षापतिः मन्यताम् अन्विति तपः तपस्पतिरिति तपः पतिः अञ्जसा सत्यम् उवेति केशम् सुविते महाधाः अगुंसुरगं सुरित्यगुंसुः अगुंसुः ते देवासोपायेति प्यायताहम् इन्द्राय एकधनविद इत्येकधनविदे येति तुभ्यम् इन्द्रः प्यायताम् येति त्वम् इन्द्राय प्यागस्व येति प्यायया सखीन संज्ञा मेधया स्वस्ति ते देवा सोमासुत्याम् असीया ज्येष्ठः राजः प्रेति इषे भगाय ऋतवादिभ्य इत्यतवादिभ्यः नमः दिवे नमः पृथिव्यै अग्ने व्रतपत इति व्रतापतेः त्वम् व्रतानाम् व्रतपतिरिति व्रतापतिः असीया मम तनोः एषा सा त्वयि या तव तनोः इयम् सा मयि सह नोः व्रतपत इति व्रतपत इति व्रतापतेः व्रतिनोः व्रतानि याते अग्ने रुद्रिया तनोः तया नः पाहि तस्याः ते स्वाहा याते अग्ने अया सजेत्यया सया रजा सयेति रजा सया हरा सयेति हरा सया तनोः वरिष्ठा गह्वरेष्ठेति गह्वरेस्था उग्रम् वचः अपेति अवधीम् क्लेशम् वचः अपेति अवधीम् स्वाहा वित्तायनीति वित्ता अयनि मे असि तिक्तायनीति तिक्ता अयनि मे असि अवेति अवतात् महानाथितम् अवतात् महाव्यथितम् विदेः अग्निः महानामा अग्ने अग्निनायाः अस्यान् पृथिव्याम् असि आयुषा नाम्ना यदि हीयत् ते अनाधृष्टमित्यनाधृष्टम् नाम यज्ञियम्
पातु प्रचेता इति प्रचेताः रुद्रैः पश्चात् पातु विश्वकर्मेति विश्वकर्माः त्वा आदित्यैः उत्तरदैत्युतोदरतः पातु शिगम्भीः असि सपत्नसाहीति सपत्नसाही स्वाहा शिगम्भीः असि सुप्रजावनिरिति सुप्रजावनिः स्वाहा शिगम्भीः असि रायस्पोषवनिरिति रायस्पोषावनिः स्वाहा शिगम्भीः असि आदित्यवनिरित्यादित्यावनिः स्वाहा शिगम्भीः असि यदि महादेवाय देवयत इति देवा यते यजमानाय स्वाहा भूतेभ्यः विश्वायुरिति विश्वायुः असि पृथिवीम् नृगम्हा ध्रुवक्षिदिति ध्रुवाक्षित असि अन्तरिक्षाम् नृगम्हा अच्युताक्षिदित्यच्युताक्षित असि दिवम् नृगम्हा अग्नेः भस्म असि अग्नेः पुरीषाम् असि सन्धे मनो मनसा सम्प्राणप्राणेन गच्छताम् वैरस्यग्निश्वाग्रेणाद्वापस्वासमारिनन्द वादस्य द्वाद्राजी भूष्णोरक्षिष्याः भूष्मणो व्यधिषतो प्रयोधन् द्वेषाः गसङ्ग्रहदपावानपुपदवशाम् वशापावानपिबद अन्तरिक्षसह विराजि स्वाहा दिश प्रदिशा आदिशो विदिशा उद्दिशो दिग्भिस्वाहा ऐन्द्रप्राणोऽङ्गेऽङ्गेदहिन्द्रवो दानोऽङ्गेऽङ्गेनधीते देवत्वर्भोरे ते सक्रं सामयितुसलक्ष्मा यद्विशोरूपं भवादि देवत्रायन्तमवासे सखायो नुत्वा माता पितरो मदन्तो समुद्रं गच्छ स्वाहा देवकं सावितारं गच्छ स्वाहा अन्तरिक्षं गच्छ स्वाहा मित्रावरो नौ गच्छ स्वाहा होराद्रे गच्छ स्वाहा छन्दां गच्छ स्वाहा द्यावा पृथिवी गच्छ स्वाहा स्वां गच्छ स्वाहा यज्ञं गच्छ स्वाहा नवो दिव्यं गच्छ स्वाहा अग्निं वै स्वानरं गच्छ स्वाहा मनो मेहार्दिश्च द्वन्दे धूमो गच्छ त्वन्तरिक्षं ज्योतिः पृथिवीं भस्मना पृणः स्वाहा आपौषादेधाम्नो धाम्नो राजग्रस्ततो वरुणो मुञ्चा मेधाहुरग्निया इति वरुणेति समामहेतो वरुणो मुञ्चा सुमित्रिया नापौषादयस्तु निमित्रिया तस्मै सन्तो योऽस्मान् वेष्टीञ्चाभयन् विष्मः इदमापप्रवाहत इत्किञ्चातिरतं मयि यद्वाहमाविद्रोहयद्वा शेभवतान् रुहृदम् हविष्मादीर्मापो हविष्माम् आविभाषति हविष्माम् देवो अध्वरो हविष्माम् अस्तु सूर्याः नेर्वोपन्नग्रहसृदासादयामि निराग्नयोर्भागधेयेस्तमित्रावरुणयोर्भागधेयेस्थ स्वेषाम् देवानाम् भागधेयेस्थ अमूर्यापसूर्येयाभिर्वा सूर्यः सह तानो हिन्वन्त्वध्वरम् हृदयत्वामनासे त्वाद्वे त्वा सूर्यायत्वा ऊर्ध्वाध्वरन्द्वदेवेषु देहि हृदयत्वामनासे त्वाद्वे त्वा सूर्यायत्वा ऊर्ध्वाध्वरन्द्वदेवेषु देहि देवस्य त्वाभिप्रारभेष्णोर्बाहुभ्यां भूष्णोस्ताभ्याम् आदाधेनार्यासीतमहं रक्षासो ग्रीवा अपि कृन्दामि योऽदभयास्मद्वेषो यभयारादीः द्वे त्वान्तरिक्षायित्वा पृथिवी त्वा सुन्धन्दान् लोकाप्येतृषदानापृषदानमसि देवस्य त्वा ऋतुप्रारभेष्णोर्बाहुभ्यां भोष्णोस्ताभ्याम् आदाधिरावालिकभीरं कृधीन्द्राय सुशोदामम् उत्तमेनाभिनोज्यस्वन्तं मधोमन्दं पयस्वन्दम् निग्राभ्यास्तु देवस्तुतस्तत्पया तमा मनो मे तत्पेदवाचं मे तत्पेदप्राणं मे तत्पेद चक्षो मे तत्पेदस्त्रोत्रं मे तत्पेद आत्मानं मे तत्पेदप्रजां मे तत्पेदपशोन्मे तर्पेदघनान्मे तर्पेदघनामे मा विद्रोषन्नाय त्वा पशुमते रुद्रवाद इन्द्रायत्वादित्यवादे
इंद्रायत्वा विमादिक्ने सेनायत्वा सोमभृतेक्नेत्वा रायस्पोषदे ते सोमधृद्योधरिप्रोधिर्यां विधुरा अन्तरिक्षे तेनास्मै जामानायोरुराये कृच्यति दात्रे वोजः स्वात्रास्थावतृतुरो राधो भूर्ता अमृतस्य पत्नीः तादेवे देवत्रयं विघ्ना हितोपाहूता सोमस्य पिबत माभिर्मा संविक्था ऊर्जं धत्स्वधिशाने वीक्वेश देवेदये धामोर्जं ददाधाम पाप्मा हतो न सोमाः प्रागभावरागधराक् सर्वदस्त्वादि साधावन्तो आह्मनिष्पारसमरीर्वेदाम् त्वमङ्गप्रशक्तुंसो देवस्याविष्ठमर्च्यम् न त्वजन्योमागमन्यस्तुमदिदेन्द्र ब्रवीमि ते वचाः पुत्राब्जे भाग्यलक्ष्मीः करदलकमले सर्वदानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणारम्भरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयि विजयतां सर्वसाम्राज्यलक्ष्मीः ईशानान्यगतस्य वेङ्कटपतेर्विष्णापरां प्रेयसीम् तद्वक्षस्थलनित्यवासरसिकां तक्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रीजां वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् सुजकाल्दाजकल्याणनिधये निधये स्थिताम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।